यदा एक एव कर्ता क्रियाद्वयं करोति एकस्याः क्रियायाः उद्देश्येन अन्यां क्रियां पूर्वमेव करोति तदा उद्देश्यक्रियायाः वाचकात् धातोः तुमुन् प्रत्ययः भवति। उदाहरणार्थं यथा रामः पठितुं शालां गच्छति। अत्र रामः पठनक्रियां गमनक्रियां च करोति। पठनक्रियायाः उद्देश्येन गमनक्रियां करोति। अन्यानि उदाहरणानि पठ् योग तुमुन् पठितुं, गम् योग तुमुन् गन्तुं, लिख् योग तुमुन् लेखितुं, खाद् योग तुमुन् खादितुं। तुमुन् प्रत्ययान्तशब्दः अव्ययं भवति। कानिचन क्रियापदानि तेषां तुमुन् प्रत्ययान्तरूपाणि। मिलति मेलितुं, नमति नन्तुं, गायति गातुं, पश्यति द्रष्टुं, पिबति पातुं, ददाति दातुं, पृच्छति प्रष्टुम्।